तत्स्वाभाव्या बुद्धि उपपत्ते इष्टाधिकारिणः चंद्रमसः स्थानात् पुनः सानुषयाः अवरोहन्ति इत्युक्तम्। भूतसूक्ष्म परिष्वक्ताः एव अवतरन्ति इति प्रथम भूतसूक्ष्म परिष्वक्ताः एव एते गच्छन्ति इति प्रथमाधिकरणे उक्तम्। द्वितीयाधिकरणे भूतसूक्ष्म परिष्वक्ताः सानुषया एव निवर्तन्ते इत्युक्तम्। इदानीं प्रश्नः अवरोहणक्रमः अथैतमेव अध्वानं पुनर्निवर्तन्ते यथेतम् आकाशम् आकाशम् आकाशाद् वायुः वायुर्भूत्वा धूमो भवति धूमो भूत्वा अभ्रं भवति अभ्रं भूत्वा मेघो भवति मेघो भूत्वा प्रवर्षति। ह्यः मया एवम् उक्तमस्ति प्रथमतः मेघः अनन्तरम् अभ्रः अभ्रम् इत्युक्तमिति मन्ये। किञ्चित् अन्यथा उक्तं चेत् परिष्कुर्वन्तु। तत्र अभ्रं भूत्वा मेघो भवति मेघो भूत्वा प्रवर्षति इति अस्ति। तत्र यथेतम् अनेवं चेत्युक्तम् अत्र तु कोऽपि क्लेशः नास्ति। तत्र अभ्रं नाम आपः बिभर्ति इति अभ्रम् मेघा एव आपुधारणसमये अभ्रम् इत्युच्यते। मिह सेचन इति धातुः यदा सेचनं भवति तदानीं मेघो भवति। प्रथमतः जलधारणम् अनन्तरं सेचनम् इति स्थितिः। अत्र यथेतम् अनेवञ्च इत्युक्तं किल आकाशादिप्रतिपत्तिः भवति किल तदानीं देवमनुष्यादिभाववत् आकाशादिभावो वा उत तत् सादृश्यापत्तिमात्रं वा इति संशयः। तत्र आकाशादिप्रतिपत्तिः यदा भवति आकाशादिप्रतिपत्तिकाले देवमनुष्यादिभाववत् देवमनुष्यादिभावः यथा भवति तद्वत् आकाशादिभावो वा नाम आकाशशरीरकत्वं वा। देवमनुष्यादिशरीरकत्वं यथा भवति तथा आकाशादिशरीरकत्वं स्वीक्रियते वा अथवा तत्सादृश्यापत्तिमात्रं वा। तत्सादृश्यापत्तिः नाम आकाशसादृश्यापत्तिः इति। तत्र पूर्वपक्षी वदति श्रद्धावस्थः अयं जीवः नाम श्रद्धावस्थभूतसूक्ष्मविशिष्टः अयं जीवः सोमराजा भवति इत्युच्यते। सोमोराजा भवति इत्यस्य सोमोराजा सम्भवति इत्युच्यते। सोमोराजा सम्भवति इत्यस्य को अर्थः दिव्यदेहविशिष्टः इत्यर्थः। तद्वत् आकाशादिभावः अविशेषात् स्वीकर्तव्यः इति पूर्वपक्षः। तत्र समाधानम् उच्यते तत्स्वाभाव्यापत्तिः इति। तत्स्वाभाव्यापत्तिर्नाम तत्सादृश्यापत्तिः। सादृश्यापत्तिर्नाम आकाशे अयं भूतसूक्ष्मविशिष्टो जीवः प्रविशति। भूतसूक्ष्मविशिष्टः जीवः आकाशे यदा तत्र युक्तो भवति तदानीम् आकाशात् पृथक् अवगन्तुम् अशक्यतया तथा प्रविशति तथा युज्यते। कुतः उपपत्तेः इति
तत्र सोमभावः मनुष्यभावश्च सुखदुःख भोगाय भवति। आकाशादो सुखदुःख उपभोगः नास्ति। अयम् जीवः भूतसूक्ष्मपरिष्वक्तः आकाशादिकम् प्राप्नोति किल, आकाशादिकम् प्राप्नोति किल, तदानीम् तस्य सुखदुःख उपभोगः कोऽपि नास्ति, सुखदुःख उपभोगः कोऽपि नास्ति। परन्तु मनुष्यभावः स्वीक्रियते इति वर्णितः, सोमभावः स्वीक्रियते इति वर्णितः, तदानीम् सुखदुःख उपभोगः वक्तव्यः। अत्र तु आकाशादो सुख दुख उपभोगाभावात् तद्भाव अनुपत्तेः, नाम आकाश शरीरकत्वं न भवति, तदापत्ति वचनं तत्संसर्ग कृत तत्सादृश्यापत्ति अभिप्रायं तत्संसर्ग हेतुकः तत्संसर्ग कृत भेदक स्थूलाकार अभावाभिप्रायम् इत्युक्तम्। भेदकः स्थूलाकारः, स्थूलाकारः नास्ति इत्यर्थः। तत् संसर्गे सति कश्चित् स्थूलाकारः भवति किल, स्थूलाकारः मनुष्यादिभावे सति स्थूलाकारः भवति किल, भूतसूक्ष्मविशिष्टम् जीववस्तु प्रविशति, तदानीम् अयम् मनुष्यः इति स्थूलाकारः अस्माभिः दृश्यते, तद्वत् स्थूलाकारः कोऽपि नास्ति इत्यर्थः। तत्स्वाभाव्यापत्तिः उपपत्तेः, उपपत्तेः नाम सुखदुःख उपभोगाय तद्भावः। अत्र तदानीमेव सुखदुःख सुखदुःख उपभोग अभावः उपपद्यते इत्यर्थः। सुखदुःख उपभोगाभावः उपपद्यते इत्यर्थः। अत्र अनन्तराधिकरणम् नातिचिरेण विशेषादिति, आकाशम् प्राप्नोति अनन्तरम् वायु वायुर्भूत्वा इत्यस्ति, धूमो भूत्वा इत्यस्ति, अभ्रम् भवति इत्यस्ति, मेघो भवति इत्यस्ति, प्रवर्षति तैः व्रीहिवाह इति वर्तते। तत्र व्रीह्यादिप्राप्तिपर्यन्तम् बहुकालम् तिष्ठति वा भूतसूक्ष्मपरिष्वक्तः जीवः? किञ्चित् कालम् तिष्ठति वा इति चेत् पूर्वपक्षी वदति नियमहेत्वभावाद् अनियमः इति। बहुकालम् तिष्ठेत्, किञ्चित् कालम् तिष्ठेत्, को नियमः इति चेत् प्राप्ते उच्यते नातिचिरेण इति। कुतः विशेषात् उत्तरत्र व्रीह्यादिप्राप्तौ अतो वै खलु दुर्निष्प्रपतरम् इति कृच्छ्रनिष्क्रमणत्वम् उक्तमस्ति। तत्र व्रीह्यादिप्राप्तिकाले अतो वै खलु दुर्निष्प्रपतरम् दुःखेन निष्क्रमणम् दुर्निष्प्रपतरम् इत्यस्ति किल प्रपततरम्, तत्र निष्क्रमणम् उच्यते, तत्र दुःखेन निष्क्रमणम् व्रीहिभावात् बहिर्गमनम् बहु दुःखेन भवति इति कथितत्वात् तत्पूर्वम् तु शीघ्रमेव निष्क्रमणमिति लभ्यते, ज्ञायते किल। तत्र समीचीनम् उदाहरणम् वदामः, समीचीनम् उदाहरणम् தேவப்பெருமாள் புறப்பாடு நிறைய மண்டபப்படி நிறைய இடத்துல இருக்கு, எல்லா இடத்துலயும் மண்டபப்படி, அஞ்சாம் உற்சவம் மண்டபப்படி, முதல்ல திருவடி கோயில்ல அப்போது மட்டத்துல ஆரம்பிச்சு மாட வீதியில அங்கங்க மண்டபப்படி, அங்கே நேராக இங்கே போய் தூப்புல் தேசியம் சன்னதியில் மண்டபப்படி, அப்புறம் அங்கங்கே மண்டபப்படி பார்த்து ஏழுறார் அப்படின்னு, இல்லை வெங்கடா மண்டபத்தில் ரொம்ப காலம் ஏழுட்டிருப்பார் தேவப்பெருமாள், இங்கேருந்து ஏழுற தேவப்பெருமாள் வெங்கடா மண்டபத்தில் ரொம்ப காலம் ஏழுட்டிருப்பார்
அப்படின்னு சொன்னால் என்ன அர்த்தம்? மற்ற இடங்கள்ல சீக்கிரமா அங்கே பாத்தியாதிகளை சீக்கிரச்சுன்னு கிளம்பிடுதுன்னு அர்த்தம் இல்லையா? இந்த கிளம்புறதுக்கு நாழியாகும் அப்படின்னா மற்ற இடங்கள்ல சீக்கிரம் புறப்பட்டுடுவார் அர்த்தம். அதுதான் அத்தோ வைகல் துர்நிஷ்பதரம் இது அத்த கஷ்டித் விசார தத்திர துர்நிஷ்பிரபதரம் இது சாந்தசா தசப்த லோக தசப்த லோப துர்நிஷ்பிரபத தரம் துக்க நிஷ்கிரமண தரம் இத்தர்த்தா இது அத்த பிரசங்காத் வியாக்கரண ரீத்தியா ரூப நிஷ்பத்தி திரஷ்டவியா வர்த்ததே. கிஞ்சித் மீமாம்சாதிகரணமபி திரஷ்டவியம். வைகானசம் பூர்வேகம் சாமபவதி ஷோடசி உத்தரே இது ஏகம் வாக்கியம் வர்த்ததே பாவப்பிரகாசிகாயாம் இது உபாத்தம். தத் விசிஷ்ய அங்கிரசாம் திராத்ரஸ்ய உத்தரே அஹனி ஷோடசி கிரக நியமஹ விஹித உத்தரே அஹம் திராத்ரஸ்ய கிரஹ்யதே இதம் பவத்பிஹி ஞாயதே மந்திராதிகரணே உக்தமஸ்தி நியம விதி லக்ஷணே. உத்தரே அஹனி திராத்ரஸ்ய கிரஹ்யதே திராத்ரஸ்ய யாகஸ்ய உத்தரே அஹனி ஷோடசி கிரஹணம் இத்துக்தம். ஷோடசி கிரகணம் விசிஷ்ய விஹிதமிதி கிருத்வா கிம் லப்யதே உத்தரே அஹன்யேவ கர்த்தவ்யம் இதி லப்யதே. சாமானியதா ஷோடசி கிரகணம் தத்ர பிராப்தம் பிரதமே அஹனி வா த்விதீயே அஹனி வா திராத்ரே ஷோடசி கிரகணம் கர்த்தும் சக்யதே. இதி வயம் வதாமஹ தத்ர வததி வைகானசம் பூர்வேஹம் சாமபவதி பூர்வே அஹனி வைகானசம் சாமபவதி ஷோடசி உத்தரே இதி உத்தரே அஹனி ஷோடசி கிரகணம் பவதி இதி விசிஷ்ய அங்கிரசாம் திராத்ரஸ்ய உத்தரே அஹனி ஷோடசி கிரகணம் உக்தம் வர்த்ததே. தனந்தரம் உத்தரே அஹம் திராத்ரஸ்ய கிரஹ்யதே இது வச்சனம் வர்த்ததே. வச்சனத்வயம் கிமர்த்தம் வச்சனத்வயம் கிமர்த்தம் இது சேத் உத்தரே அஹம் திராத்ரஸ்ய கிரஹ்யதே இது சாமான்ய வச்சனேன ஷோடசி கிரஹண நியமஹ லப்தே சதி லப்தஸ்சேத் வைகானசம் பூர்வேஹம் சாமபவதி ஷோடசி உத்தரே இதி அங்கிரசாம் திராத்ரஸ்ய உத்தரே ஹனி ஷோடசி கிரகணம் கிமர்த்தம் உக்தம் இதி சேத் அன்யேப்யா திராத்ர அந்தரேப்யா வியாவிருத்திஹி உச்யதே. ஞாயிற்றுக்கல தத்வத் அத்ர சாமான்யத அநியமேன துக்க நிஷ்கிரமண தரத்துவம் பிராப்தமேவ கிஞ்சித் காலம் திஷ்டதி அத்வா அதிக காலம் வா திஷ்டதி இத்யத்ர இது நியமா நாஸ்தி தரிஹி அதிக காலஸ்திதிரபி பிராப்தா பிராப்தாயாம் சத்யாபி அதிகாலஸ்திதௌ புன அதோவைகல துர்நிஷ்பதரம் இது கதனம் தாவத் ரீஹியாதிபாவேவ ஏவம் அந்நத்த ததா நாஸ்தி இது வதத்தி. தத்ர துர்நிஷ்பிரபதரம் இத்தஸ்தி கல லுடந்த சப்த லுடந்த சப்த இது சாமானியதா பிரமணம் பிரமா பவே ததா நாஸ்தி கலந்த சப்த அயம் தயோரேவ கிருத்யர்த்த கலர்த்தாக சூத்திரம். துர்நிஷ்பிரபத
दुहु निहि प्र पत तर एते शब्दाः अत्र सन्ति। दुहु निहि प्र पत एतत् शब्दाद् उपरि आतिशायिनीके छान्दसे तर प्रत्यये सति छान्दसे तर प्रत्यये सति तत्र तशब्द लोके लोपे सति दुर्निष्प्रपततरम् दुर्निष्प्रपतरम् इति रूपं सिद्ध्यति। तर्हि अतिशयः तावत् प्रतियोग्यपेक्षः वर्तते। किम् अपेक्ष्य अतिशयः इति चेत् प्राग् अनुक्रान्त आकाशादीनां बुद्धिसन्निधानात् तत् प्रतियोगित्वेन अन्वयः स्याद् इति। इति अत्र स्थितिः वर्तते। तत्र अन्ये प्रकाराः अपि दृश्यन्ते। तत्र उपनिषद्भाष्यं दृश्यताम्। तत्र भावप्रकाशिकापेक्षया किञ्चित् सुलभतया वर्णनं कृतं वर्तते अस्मिन् विषये। अन्याधिष्ठिते पूर्वद अभिलापादिति अन्तिमम् अधिकरणम् अस्मिन् पादे। एतावता किमुक्तम्? अवरोहन्तः जीवाः आकाशादि सादृश्यं प्राप्नुवन्ति। व्रीह्यवस्थानं यदा भवति तदानीं तावत् दुःखनिष्क्रमणतरत्वम् उक्तं वर्तते इति। तत्र मेघो भूत्वा प्रवर्षति त इह व्रीह्यवाः ओषधि वनस्पतय तिलमाशा इति जायन्ते इति उक्तम्। मेघो भूत्वा प्रवर्षति इत्युक्त्वा श्रुतिः वदति ते इह व्रीहियवाः ओषधि वनस्पतयः तिलमाशाः इति जायन्ते इत्युक्तम्। तत्र प्रश्नः, व्रीह्यादि शरीरकाः जीवाः केचित् व्रीह्यादिशरीरकाः जीवाः केचित् तेषु जीवेषु भूतसूक्ष्मपरिष्वक्ताः अयम् जीवः आश्लेषम् करोति। आश्लेषम् करोति इति उच्यते वा? अथवा व्रीह्यादिशरीरकाः जायन्ते एते जीवाः इति पक्षद्वयम् ज्ञातं वा? विकल्पो ज्ञातो वा? तत्र व्रीह्यादिशरीरैः तथा नास्ति किल। तत्र कश्चित् जीवः वाचिकैः पक्षिमृगता श्लोकः अस्ति किल, स्थावरतां यान्ति अस्ति किल, स्थावरतां यान्ति न कोऽर्थः, जीव एव किल ते। व्रीह्यादिशरीरकाः जीवाः सन्ति। तत्र तच्छरीरविशिष्टजीवाः पूर्वमेव सन्ति। तत्र भूतसूक्ष्मपरिष्वक्तः जीवः अवतरति किल, सः तत्र संश्लेषं प्राप्नोति इति उच्यते वा? तथा नास्ति। व्रीह्यादिशरीरकः एव अयम् भवति इति प्रश्नः। अत्र अयम् प्रश्नः कथम् जातः? पूर्वमेव अस्माभिरुक्तम् किल, तत्स्वाभाव्यापत्तिरुपपत्तेरिति सादृश्यमात्रम् शरीरशरीरभावः नास्ति इति पूर्वमेव उक्तम् किल इति चेत् अत्र अधिका शङ्का भवति। पूर्वपक्षी मन्यते जायन्ते इति वचनात् देवो जायते मनुष्यो जायते इत्यादिवद् व्रीह्यादिशरीरा एव ते जायन्ते भूतसूक्ष्मपरिष्वक्ताः जीवाः इति। तत्र आकाशाद्वायुम् वायुर्भूत्वा धूमो भवति इत्यादौ तु जनिधातुः नास्ति, अत्र तु जनिधातुः वर्तते इति पूर्वपक्षः समाधानं वदति। अन्याधिष्ठिते पूर्वदभिलापात्
जीवांतरेण अधिष्ठिते वीह्यादि शरीरे तेषां संश्लेष मात्रमेव कुतः पूर्ववत अभिलापात् आकाशादि मेघ पर्यंतवत् पूर्ववत् केवल तद्भाव अभिलापात् केवल तद्भाव सादृश्य भाव एव अभिलप्यते सादृश्य भाव अभिलापात् आकाशादि मेघ पर्यंतवत् केवल तद्भाव अभिलापात् यत्र हि भोक्तृत्वम् अभिप्रेतम् तत्र तत् साधनभूतम् कर्म अभिलप्यते भोक्तृत्वम् अभिप्रेतम् चेत् कर्म उच्यते किल रमणीयचरणाः कपूयचरणाः इति एते हि एतादृश कर्मानुष्ठानम् कृतम् अतः भोक्तृत्वम् भवति इति अत्र तु किमपि कर्म अभिलापः नास्ति किल अत्र तु कर्माभिलपनम् किमपि नास्ति इह च आकाशादिवत् नाभिलप्यते कर्म फलप्रदाने प्रवृत्तस्य स्वर्गोपभोग्य फलस्य इष्टादे कर्मण स्वर्ग उपभोगादेव समाप्तत्वात् ज्ञातं वा तत्र फलप्रदाने प्रवृत्तं कर्म अस्ति तत्कर्म स्वर्गाद्यर्थम् अस्ति स्वर्गादिकं दत्तं तत्कर्म तु गतम् अनारब्धकर्म यदस्ति किल अनारब्धकर्म न फलभोगं नारब्धवत् कर्म तत्कर्मणः फलम् अनन्तरं भविष्यति कदा कपूयचरणाः रमणीयचरणाः इत्युक्तरीत्या व्रीह्यादि स्थाने तत्फलानुभवः नास्ति अतः अत्र व्रीह्यादिशरीरकत्वम् इति उच्यते यदि वक्तव्यं तर्हि भोगो वक्तव्यः भोगो वक्तव्यः भोगो वक्तव्यश्चेत् कर्म वक्तव्यम् हेतुभूतम् तद् नास्ति अतः आकाशादिभाववचनवत् व्रीह्यादिभावेन जन्मवचनम् औपचारिकम् इति अशुद्धमिति चेन्न शब्दात् नैतदस्ति यद् अन्याधिष्ठिते व्रीह्यादिशरीरे संश्लेषमात्रम् भोक्तृत्व हेत्वभावात् न व्रीह्यादिभावेन जन्मैति तत्र वदति अन्याधिष्ठिते व्रीह्यादिशरीरे संश्लेषमात्रं स्वीक्रियते भूतसूक्ष्मयुक्तस्य जीवस्य न तु व्रीह्यादिशरीरकत्वम् कुतः भोक्तृत्वहेतुकर्म नास्ति भोक्तृत्वहेतोः कर्मणः अभावे शरीर शरीरी भावोपि नास्ति इत्युक्तम् तत्र वदति भोक्तृत्व हेतुः वर्तते इति किम् इति चेत् सम्यक् वदति अनेन तावत् किञ्चित् कर्म अनुष्ठितम् तस्य फलरूपतया स्वर्गः प्राप्तः येन कर्मणः स्वर्गप्राप्तः तत्कर्म निरवशेषं गतम् येन कर्मणा अनेन पुनर्जन्म प्राप्तव्यं तत्कर्म फलमनन्तरमेव दास्यति मध्ये व्रीह्यादिसम्बन्धकाले भोक्तृत्वहेतुभूतं किं कर्म अस्ति इति किल पृष्टम् तत्र वदति येन कर्मणा स्वर्गप्राप्तः तेनैव कर्मणा व्रीह्यादिशरीरकत्वमपि प्राप्यते तत्र कथम् मध्ये कर्म नास्ति सन्तोष्टुं शक्यते मध्ये व्रीहिशरीरकजन्मानुगुणकर्म तदेव व्रीहिशरीर तत्र व्रीहिशरीर शरीरं किमर्थम् भोगार्थं किल तर्हि भोक्तृत्व अनुगुणं शरीरम् तच्छरीरार्थं किञ्चित् कर्म अपेक्षितं किल तत्कर्म अस्य नास्ति कथम् इति चेत् वदामि अयं जीवः स्वर्गं गच्छति स्वर्गफलमनुभवति पुनः जन्म प्राप्नोति जन्मप्राप्त्यर्थं पञ्चमाहुतिः वर्तते पञ्चमाहुत्यनन्तरं किल जन्म भवति इदानीं पञ्चमाहुतिः पूर्णा न भवति व्रीह्यादिप्राप्तिकाले तदेव भोः
तत् स्वर्गप्राप्त्यनन्तरं तस्य अनन्तरस्थानं किं भवति? मनुष्यजन्मैव मनुष्यजन्म वा भवतु, वराहजन्म वा भवतु, अन्यत् जन्म वा भवतु, मध्ये किं जन्म अस्ति तस्य? तथा व्रीहिजन्मपि भवितुं शक्यते. व्रीहिजन्म भवति चेत् पञ्चमाहुतिः, तत्र व्रीहिजन्म तु भिन्नम्. व्रीहिजन्म पञ्चमाहुतिनिरपेक्षजन्म. इदानीम् अस्माभिः पञ्चमाहुतिः येषाम् अस्ति तेषां विषये विचार्यते. कस्यचित् पुरुषस्य स्थावरभावः भवति इति मन्यता, कर्मवशात् तद्विषये अस्माकं चिन्ता नास्ति. पञ्चमाहुतिर्येषामस्ति तेषां विषये चिन्ता वर्तते. पञ्चमाहुतिः एतावत् पर्यन्तं पूर्णा न भवति, योषिति किल पञ्चमाहुतिः भवति. इदानीं प्रश्नः ज्ञातं किल? तदानीं जन्म हेतुभूतं, शरीरसम्बन्धहेतुभूतं कर्म नास्ति किल इति प्रश्नः. तत्र वदति अस्ति, अयं पुरुषः केनचित् कर्मणा स्वर्गं प्राप्तवान् किल, तत् कर्म यागरूपं कर्म किञ्चित् अशुद्धमिश्रणं वर्तते. अग्निशोमीय पशुहिंसा कृता, अतः यागफलं स्वर्गमनुभवति. तत्र हिंसा कृता किल, तत्फल अनुभवार्थं व्रीह्यादिशरीरकत्वं प्राप्नोति इति. किञ्चित् अनुभोक्तव्यं किल? हिंसा च न हिंस्यात् सर्वाभूतानि इति निषिद्धत्वात् पापमेव. तत्र पृच्छति पदाहवनीयन्यायः भवतु, उत्सर्गापवादन्यायः. न हिंस्यात् सर्वाभूतानि इति शास्त्रम् अग्निशोमीय प्रभृति वैध हिंसा व्यतिरिक्त विषयकम् इति चेत् तदेव उत्सर्गापवादन्यायः. जिज्ञासाधिकरणश्रुतप्रकाशिकायां कः उत्सर्गापवादः, गोबलिवर्गः कः, सामान्यविशेषन्यायः कः इति उक्तमस्ति. भिन्नविषयत्वात् तत्र उच्यते भिन्नविषयत्वम् अस्ति. भिन्नविषयत्वमस्ति किं तत्र? आहवनीये जुहोति इति वाक्येन यज्जुहोति तदाहवनीये इति होमसामान्ये आहवनीय अधिकरणकत्वं प्राप्तम्. तत्र सप्तमे पदे जुहोति इति वाक्येन तत्र विरोधो जातः. होमत्वावच्छेदेन आहवनीय अधिकरणकत्वे सति सामानाधिकरण्येन बाधः प्रसर्जति. कस्मिंश्चित् होमविशेषे पदस्थानकत्वम् उच्यते चेत् बाधो भवति. अत्र तु भिन्नविषयकत्वं वर्तते, अतः उत्सर्गापवादन्यायः नास्ति. अयमाशयः क्रतूपकारकत्वविषयकम् एकं वाक्यम्, अन्यत्तु प्रत्यवायफलविषयकम्. अयं विषयः सम्यक् अत्र उपात्तः, शास्त्रदीपिकायाम् उपादितः वर्तते. साङ्ख्यमतनिरूपण अवसरे साङ्ख्याः एवं ब्रुवन्ति, तत्र पश्यन्तु, क्षीरं पित्तोपहतस्य रक्षकम्, अन्यस्य तावत् बाधकं भवति. तथा नास्ति, पङ्क्तिः अन्यादिशी वर्तते. यथा क्षीरं किमस्ति? व्याधिविशेषः तस्य बाधकम् इति वाक्येन विरोधः इत्यस्ति. अस्तु, पित्तोपहतस्य क्षीरं रक्षकम्. पित्तोपहतस्य तावत् क्षीरम् अनिष्टं भवति, परन्तु रक्षकम्. पित्तोपहतस्य क्षीरं रक्षकम् इत्युच्यते. अन्यस्य बाधकं भवति, तद्वत्
अग्निशोमीय पशु हिंसा कर्तव्या इति उच्यते कृतूपकारकत्वेन। कृतूपकारकत्वेन अग्निशोमी पशु हिंसा कर्तव्या, परंतु हिंसात्वेन रूपेण प्रत्यवाय फलकत्वम् अस्ति। प्रत्यवाय फलकत्वम् अस्ति, तदेव अत्र उच्यते अग्निशोमीय पशुहिंसा। अग्निशोमीय हिंसा विधि हिंसायाः कृतूपकारकत्वं बोधयति, न हिंस्यादिति तु हिंसायाः प्रत्यवाय फलकत्वं बोधयति। अत्र हिंसा सामान्य रूपेण प्रत्यवाय फलकत्वम् अस्ति, अग्निशोमीय हिंसात्वेन रूपेण कृतूपकारकत्वं वर्तते इति। तर्हि अत्रापि यः प्रमेयपूर्वकः पितोगतश्च तस्य क्षीरदर्शने तु बाधकं भवति एव इति उक्तं। तत्र किं भवति, पित्तशान्तिर्भविष्यति, तत्र प्रमेयः इति व्याधिः वर्तते इति कृत्वा तस्य व्याधेः वर्धनं भविष्यति। किम् एकस्मिन्नेव क्षीरे कथं रक्षकत्वं बाधकत्वं च इति विरोधाशङ्का, तत्र रक्षकत्वं किम् अपितोपदनिरूपितं, बाधकत्वम् अन्यनिरूपितं, तथैव अग्निशोमी हिंसा क्रियते। अग्निशोमी हिंसा तावत् कृतूपकारिका वर्तते, अतः क्रतुः पूर्णः भवति, स्वर्गोस्तु भविष्यति। हिंसा कृता इति हेतोः पुरुषस्य प्रत्यवायः भवति, कृत्वर्थत्वं पुरुषार्थत्वम् इति वदेयुः। कृत्वर्थत्वमपि इष्यते, पुरुषार्थत्वम् इष्यते। कृत्वर्थत्वे एव यदि विरोधः उच्यते तदानीं दोषः किल। अथोच्येत तदनन्तरं वदति अग्निशोमीयादिषु विधितः प्रवृत्तेः न तद्विषयम् निषेधविधिः आस्कन्दति इति। तत्र उच्यते अग्निशोमीयहिंसायाम् अयम् विधिना प्रवृत्तः। अग्निशोमीयहिंसायाम् अयम् पुरुषः विधिना प्रवृत्तः, अग्निशोमीयादिषु विधितः प्रवृत्तेः न तद्विषयम् निषेधविधिः आस्कन्दति, विधिना प्रवृत्तः रागविषयत्वात् तस्य इति। रागतः प्रवृत्ता या हिंसा, सा हिंसा निषेध्या। न हिंस्या सर्वाभूतानि इति निषेधः रागविषयक, रागप्राप्तहिंसा विषयकः इति चेत् तत्र उच्यते नैवम्। इहापि रागप्राप्तेः अविशिष्टत्वात् अत्रापि रागप्राप्तिः अविशिष्टा वर्तते। अत्रापि रागप्राप्तिः अविशिष्टा कथम् इति चेत् स्वर्गकामो यजेत इति कामिनः कर्तव्यतया यागः उपदिष्टः। यागस्वर्गसाधनमिति अवगत्य फलरागात् यागे सः प्रवर्तते, अतः अत्रापि अग्निशोमीयपशुहिंसायाम् रागतः प्रवृत्तिः वर्तते, रागप्राप्तत्वं वर्तते इति। अग्निशोमीयादिष्वपि तेषाम् फलसाधनभूतस्य यागादे उपकारकत्वम् शास्त्रादवगम्य रागादेव प्रवर्तते, तत्रापि रागादेव प्रवर्तते, स्वर्गे इच्छा वर्तते, स्वर्गे इच्छा वर्तते, स्वर्गसाधने यागे प्रवर्तते, अयञ्च सोमयागः अग्निशोमीयहिंसां विना न भवति इति कृत्वा अग्निशोमीयहिंसायां तत्र रागतः प्रवर्तते, न कश्चित् विशेषः। लौकिक्यामपि हिंसायां केनचित् प्रमाणेन हिंसाया स्वसमीतसाधनत्वम् अवगत्य
राजा प्रवर्तते इति न कश्चन विशेषः तथा नित्येष्वपि कर्मसु सर्ववर्णानां स्वधर्मानुष्ठाने परम अपरिमितं सुखम् इत्यादि वचनात् फलसाधनत्वम् अवगम्य रागादे एव प्रवृत्तिरिति तेषामपि अशुद्धियुक्तत्वम् अत्र एतावता किम् उक्तम् स्वर्गार्थ ज्योतिष्टोम यागः किञ्चित् अशुद्धमिश्रः इत्युक्तम् तथैव नित्यकर्मानुष्ठानं क्रियते नित्यकर्मानुष्ठानं नाम पञ्चमहायज्ञानुष्ठानम् अग्निहोत्रादिकं क्रियते अयं सोमयागः अपि नित्यकर्म वसन्ते वसन्ते ज्योतिषायजेत इत्यस्ति किल तत् सर्ववर्णानां स्वधर्मानुष्ठाने परम् अपरिमितं सुखम् इति वचनात् फलसाधनत्वम् अवगतम् फलसाधनत्वम् सुखसाधनत्वम् अवगतम् अपरिमितसुखसाधनत्वम् अवगतम् अनन्तरं किं करोति अयं पुरुषः नित्यकर्मानुष्ठानं करोति नित्यकर्मानुष्ठाने हिंसामिश्रत्वमस्ति हिंसामिश्रत्वं कथमस्ति अयं जनः वैश्यदेवमन्त्रे अन्नं भगवते निवेदितमस्ति अन्नेन वैश्यदेवं करोति अन्नं कथं भवति व्रीहिभिर्भवति व्रीहिणां तत्र किं भवति अवघातः कर्तव्यः पेषणं कर्तव्यम् एवं रीत्या बहूनि कार्याणि भवन्ति तत्र तत्र जन्तूनां नाशः प्रसक्तः जन्तूनां नाशः प्रसक्तः उलूखले मुसले यच्च शूर्पे आशिश्लेष दिशति यत् कपाले इत्यस्ति बहुत्र अस्य सम्बन्धः वर्तते व्रीह्यादीनाम् एवञ्च नित्यकर्मस्वपि कथञ्चित् अशुद्धियुक्तत्वं वर्तते अतः इष्टादीनां पापमिश्रत्वेन अशुद्धियुक्तानां स्वर्गे अनुभाव्यं फलं स्वर्गे अनुभूय हिंसांशः कश्चिदस्ति किल तस्य फलं व्रीह्यादिस्थावरभावेन अनुभूयते अनन्तरजन्म यद्भवति पञ्चमाहुत्यनन्तरं भविष्यति किल तद्धेतुभूतकर्मणा अनुभूयते इति नोच्यते स्वर्गसाधनभूतकर्मणा एव व्रीह्यादिशरीरकत्वं प्राप्य किञ्चित् भोगम् अनुभवति इति शरीरजैः कर्मदोषैः याति स्थावरतां नरः इति स्थावरभावः पापफलम् इति स्मरन्ति मुनयः अतः व्रीह्यादिभावेन भोगाय अनुशयिनः जायन्ते इति पूर्वपक्षः तत् समाधानं वदति तन्न कुतः शब्दादिति अग्निशोमियादेः संज्ञपनस्य स्वर्गलोकप्राप्तिहेतुतया हिंसात्वाभावशब्दात् अग्निशोमियादेः संज्ञपनम् यदस्ति तस्य स्वर्गलोकप्राप्तिहेतुत्वम् अस्ति इति कृत्वा हिंसात्वाभावशब्दः वर्तते हिंसात्वाभावशब्दः वर्तते शब्दादित्यस्य हिंसात्वाभावशब्दः तत्र पशोः संज्ञपनम् यदि क्रियते संज्ञपनं नाम मरणं मारणं संज्ञपनशब्दस्य मारणम् इत्यर्थः तत्र तेन स्वर्गलोकप्राप्तिः भवति इत्युच्यते हिरण्यशरीरः ऊर्ध्वः स्वर्गलोकमेति शतपथब्राह्मणे हिरण्यशरीरः अयम् अजः ऊर्ध्वम् ऊर्ध्वः स्वर्गलोकमेति उच्यते तर्हि स्वर्गलोकप्राप्तिः उच्यते तर्हि कथम् हिंसात्वं वक्तुं शक्यते सुवर्गय्या हि पथिभिर्देवयानैरोषधीषु प्रतितिष्ठा शरीरैः इति श्रुतिः यजमानः वदति सुवर्गय्या हि त्वं स्वर्गय्या हि पथिभिः देवयानैः ओषधीषु प्रतितिष्ठा शरीरैः ओषधिनिर्मितशरीरैः स्वर्गय्या हि
तरी स्वर्गलोक साधन संज्ञपर भवति चेत् तरी कथम हिंसा स्यात्। अतिशयी तत्र वदति अतिशयित अभ्युदय साधन भूतो व्यापार अल्प दुखदोपि न हिंसा प्रत्युतर क्षणमेव। स्पष्टमस्ति वा? अर्थ स्पष्ट तदेव अत्र उच्यते अतिशयित अभ्युदय साधन भूतो व्यापार अल्प दुखदोपि न हिंसा प्रत्युतर क्षणमेव। तथा च मंत्रवर्ण न वाऊ वेतन्म्रियसे नरिष्यसि देवागम विदेशि पथि भी सुगे भी यत्र यन्ति सुकृतो नापि दुष्कृतः तत्र त्वादेव सविता दधातु इति। न वै ऊ एतत् म्रियसे, अरे त्वं न म्रियसे न ऋष्यसि, ऋष्यसि इत्यस्य हिंस्यसे इत्यर्थः। त्वं न हिंस्यसे देवागम इत येषि पथिभिः सुगेभिः, सुगेभिः न सुग, सुग पथिभिः देवान् येषि देवान् त्वं प्राप्स्यसि, प्राप्य प्राप्नोषि इति वक्तुं शक्य, प्राप्नोषि इत इति अव्ययम्। यत्र यन्ति सुकृतः नापि दुष्कृतः तत्रत्वादेव सविता दधातु। यत्र स्वर्गे सुकृतः यन्ति दुष्कृतः नयन्ति तत्र देवः त्वा सविता दधातु, सविता देवः त्वा दधातु, त्वां स्थापयतु इति वदति। चिकित्सकं च तदा तादात्विक दुःखकारिणमपि रक्षकमेव वदन्ति पूजयन्ति च तज्ज्ञान। तादात्विक अल्प दुःख कारणमपि चिकित्सकं जनाः रक्षकमेव मन्यन्ते पूजयन्ति च तज्ञः। तस्य चिकित्सां यः जानाति सः पूजयति, अयं महान् अस्ति इति सामान्यजनः न जानात्यपि। तदेव आळ्वाशी सुक्ति वाळालु चुडिनुं मरुत्तु अन्बा माळाद कादल नोयाळन् वित्तु कोटम्मा पासुरं सर्वं तत्र किं वेदान्त विचाररूपं भवेत्। वित्तुव कोटम्मा इति परमार्थद्रोणी मध्ये वित्तुव कोडु इति एकं दिव्यस्थानम्, अयं दिव्यदेशः, तत्र वर्तमानः भगवान् वित्तुव कोटम्मा, तस्य विषये अयं पद्यभागः वर्तते। वाळालु चुडिनं मर्तुवन् बाल माळाद कादल नोयाळ इति। योने शरीरम् योनि प्राप्ते पश्चादेव रेतस्तिग्योथ अन्तरम् व्रीह्यादि भाववचनानन्तरम् यो यो हि अन्नमत्ति यो रेतस्सिञ्चति तद्भूय एव भवति इति। रेतस्सिग् भावः अनुशयिनां श्रूयमाणः यथा तद्योगमात्रं प्रतिपादयति तद्वत् व्रीह्यादि भावोऽपि इत्यर्थः। रेतस्सिग्योथ रेतस्सिग्योगः अथ अथ व्रीह्य अथ पिर्पिन्द् एतदनन्तरं व्रीह्यादिभाववचनानन्तरं यो यो हि अन्नमत्ति यः रेतस्सिञ्चति सः भूये भवति इति रेतस्सिग्भावः उक्तः। तत्र रेतस्सिञ्चति इत्यत्र रेतस्सिग्भावः इत्यस्ति, अनुशयिनां रेतस्सिग्भावो नाम रेतस्सिग्योगः रेतसम्बन्धः। तत्र रेतशरीरकत्वं केनापि नोच्यते, रेतशरीरकत्वं केनापि नोच्यते, तद्वत् यथा रेतसम्बन्धः रेतसम्बन्धमात्रं जीवस्य तद्वत् अत्रापि व्रीहि सम्बन्धमात्रं वक्तव्यम् इति। अत्र अर्थः लिखितः तद्भूय एव भवति सः इति अध्याहारः,
भूयः पश्चात् तद्भवति रेतसिक् भवति। यः अन्नमत्ति यः रेतस्सिञ्चति सः भूयः भूयः पश्चात् रेतसिक् भवति रेतसिक् योगी भवति। यः रेतस्सिञ्चति सः रेतसिक् पश्चात् रेतसिक् योगी भवति रेतसिक् भवति इत्यर्थः। योने शरीरम् इति योनिप्राप्तेः पश्चादेव अनुशयिनां शरीरप्राप्तिः उक्ता। योनेः योनिप्राप्तेः पश्चादेव अनुशयिनां शरीरप्राप्तिः उक्ता, तदेव मया पूर्वमेव उक्तम्। योनिप्राप्तिः यदा भवति तदनन्तरमेव शरीरप्राप्तिः, ततः प्राक् शरीरशरीरभावः नास्ति। तत्रैव सुखदुःख उपभोगसद्भावात् योनिप्राप्तिः यदा भवति तदानीमेव शरीरप्राप्तिः, शरीरप्राप्तावेव सुखदुःख उपभोगः भवति। योनौ अस्य शरीरप्राप्तिः यदि भवति तदनं सुखदुःख उपभोगः आरभ्यते। तदानीं गर्भकाले सः सुखदुःखादिकम् अनुभवति किल, सुखदुःखादिकम् अनुभवति किल। तत्र एवं तत्र वर्तते किल, पुराणादो वर्तते पराशरः, तत्र किं भवति, गर्भकाले एव सम्पूर्णं वेदम् अधीतवान् वसिष्ठः। स्वस्य स्नुषायाः पार्श्वे आसीत् वसिष्ठस्य स्नुषा शक्तेः पत्नी। शक्त्यादयः शतं पुत्राः राक्षसेन भुक्ताः दिवङ्गताः। वसिष्ठस्य स्नुषा आसीत् काचित्, तस्याः नाम न जाने, तस्याः गर्भे पराशरः ऋषिः आसीत्। तदानीं तावत् वसिष्ठः वेदं सर्वदा अनुचानः एव आसीत्। श्रुत्वा श्रुत्वा गर्भस्थः पराशरः गर्भकाले एव तत् वेदाध्ययनसम्पन्नः इत्युच्यते। तत् कथं भवति? तर्हि शरीरवत्त्वे किल भवति, शरीरवत्त्वे तदानीं भोगः जातः, वेदाध्ययनसम्पत्तिरपि कश्चित् भोगः किल इति। अतः प्राग् आकाशादिप्राप्तिप्रभृति तद्योगमात्रमेव योनेः शरीरप्राप्तिः। योनेः यतः शरीरप्राप्तिः, ततः प्राक् योनिप्राप्ते प्राग् सादृश्यमात्रमेव इति। अत्र अधिकरणे कश्चित् अंशः अस्माभिः द्रष्टव्यः। हिंसालक्षणम् अस्माकं सिद्धान्ते किम् उच्यते, तद् तन्मात्रं द्रष्टव्यम्। हिंसिधातोः कृत्वर्थ पुरुषार्थ हिंसाद्वय साधारण्येन शब्दशक्तिः वर्तते। मरणानुकूलव्यापारः हिंसा, तर्हि वैधहिंसा हिंसैव नास्ति इति भगवता भाष्यते किल। हिंसात्वाभावशब्दादिति भगवता बादरायणेन उक्तं किल, तर्हि वैधहिंसा यदि हिंसा न भवति तर्हि हिंसालक्षणं तत्र आयाति किल कथम् इति प्रश्नः। तत्र समाधानम् एवम् उच्यते, तीव्रवेदना जनकः व्यापारः हिंसा इति यथाश्रुतार्थः। यथाश्रुतार्थः अस्माभिस्तु एवमुच्यते, अर्थापहार कषाप्रहारादिना महतीं वेदनां कश्चित् उत्पादयति। तत्र हिंसकत्वव्यवहारः वर्तते। वेदनोत्पत्त्यनुकूलव्यापारः हिंसा,
इति भवति। परंतु व्रण चिकित्सके तादात्विक तीव्र वेदनोत्पादके हिंसकत्व व्यपदेशः नास्ति। तीव्र वेदनाम् उत्पादयति कश्चित् व्रण चिकित्सकः तस्य विषये हिंसकत्व व्यपदेशः नास्ति। अतः किं कर्तव्यम् इति चेत् बलवद् इष्ट अजनकत्वे सति दुःख साधन व्यापारः हिंसा इति वक्तव्यम्। अत्र कषाताडनादिकं वर्तते किल, तत्र बलवद् इष्ट जनकत्वं नास्ति। बलवद् इष्ट अजनकत्वे सति दुःख साधन व्यापारः सः। व्रणचिकित्सकस्य यो व्यापारः सः यद्यपि दुःख साधनम् वेदनोत्पत्ति जनकः व्यापारः, परन्तु बलवत् इष्ट अजनकः। बलवत् इष्ट अजनकः इति वक्तुं न शक्यते, बलवत् इष्ट जनकः। मरणोद्देश्यक मरणानुकूल व्यापारेपि मरणोद्देश्यक मरणानुकूल व्यापारः हिंसा इति वदन्ति। तत्रापि बलवदिष्ट अजनकत्वे सति अनिष्ट साधन व्यापारत्वम् इति हिंसा पद प्रवृत्ति निमित्तं वर्तते इति कृत्वा मरणोद्देश्यक मरणानुकूल व्यापारत्वं पृथक् हिंसा पद प्रवृत्ति निमित्तम् इति न कल्पनीयम् इति सिद्धान्तः अत्र महता प्रबन्धेन विमर्शानन्तरं कृतः वर्तते भावप्रकाशिकायां।